శ్రీగణేశాయ నమః. శ్రీసరస్వత్యై నమః. శ్రీగురుభ్యో నమః. శ్రీమన్నారాయణీయం 72వ దశకం. శ్రీమన్నారాయణీయం 2సప్తతితమం దశకం. కంసోऽथ నారదగిరా వ్రజవాసినం త్వాం ఆకర్ణ్యదీర్ణహృదయः సహి గాధినేయం. सोऽयं रथेन सुकृती भवतो निवासं गच्छन् मनोरथगणां स्त्वयि धार्यमानान् आस्वादयन् मुहुरपाय भयेन दैवं सम्प्रार्थयन् पथि न किञ्चिदपि व्यजानात्. द्रक्ष्यामि वेदशतगीतगतिं पुमांसं स्प्रक्ष्यामि किंचिदपि नाम परिष्वजेयं. किं वक्ष्यते स खलु मां क्व नु वीक्षितः स्यात् इत्थं निनाय स भवन्मयमेव मार्गम्. द्रक्ष्यामि वेदशतगीतगतिं पुमांसं स्प्रक्ष्यामि किंचिदपि नाम परिष्वजेयं. किं वक्ष्यते स खलु मां क्व नु वीक्ष्यते स्यात् इत्थं निनाय स भवन्मयमेव मार्गम्. भूयः क्रमादभिविशन् भवदङ्घ्रिपूतं बृन्दावनं हरविरिञ्च सुराभिवन्द्यम्. आनन्दमग्न इव लग्न इव प्रमोहे किं किं देशान्तरमवाप न पङ्कजाक्ष. भूयः क्रमादभिविशन् भवदङ्घ्रिपूतं बृन्दावनं हरविरिञ्च सुराभिवन्द्यम्. आनन्दमग्न इव लग्न इव प्रमोहे किं किं देशान्तरमवाप न पङ्कजाक्ष. पश्यन्न वन्दत भवद्विहृतिस्थलानि पांसुष्वेष्टितभवच्चरणाङ्कितेषु. किं ब्रूमहे बहुजना हि तदापि जाताः एवं तु भक्तितरला विरलाः परात्मन्. पश्यन्न वन्दत भवद्विहृतिस्थलानि पांसुष्वेष्टितभवच्चरणाङ्कितेषु. किं ब्रूमहे बहुजना हि तदापि जाताः एवं तु भक्तितरला विरलाः परात्मन्. पश्यन्न वन्दत भवद्विहृतिस्थलानि पांसुष्वेष्टितभवच्चरणाङ्कितेषु. किं ब्रूमहे बहुजना हि तदापि जाताः एवं तु भक्तितरला विरलाः परात्मन्. सायं सका गोपभवनानि भवच्चरित्रा गीतामृतप्रसृतकर्णरसायनानि. पश्यन् प्रमोदसरितेन किलोह्यमानो गच्छन् भवद्भवन सन्निधिमन्वयासीत्. सायं स गोपभवनानि भवच्चरित्रगीतामृतप्रसृतकर्णरसायनानि. पश्यन् प्रमोदसरितेव किलोह्यमानो गच्छन् भवद्भवनसन्निधिमन्वयासीत्. तावद्ददर्श पशुदोहविलोकलोलं भक्तोत्तमागतिमिव प्रतिपालयन्तं. भूभन्भवन्तमयमग्रजवन्तमन्तः ब्रह्मानुभूतिरससिन्धुमिवोद्वमन्तं. तावद्ददर्श पशुदोहविलोकलोलं भक्तोत्तमागतिमिव प्रतिपालयन्तं. भूमन्भवन्तमयमग्रजवन्तमन्तः ब्रह्मानुभूतिरससिन्धुमिवोद्वमन्तं. सायन्तनाप्लवविशेषविविक्तगात्रौ द्वौ पीतनीलरुचिराम्बरलोभनीयौ. नातिप्रपञ्चद्रुतभूषणचारुवेषौ मन्दस्मितार्द्रवदनौ स युवां ददर्श. सायन्तनाप्लवविशेषविविक्तगात्रौ द्वौ पीतनीलरुचिराम्बरलोभनीयौ. नातिप्रपञ्चधृतभूषणचारुवेषौ मन्दस्मितार्द्रवदनौ स युवां ददर्श. दूराद्दतात् समवरुह्य समन्तमेनम् उत्थाप्य भक्तकुलमौलिमथोपगूहन्. हर्षान्विताक्षरगिराकुशलानुयोगी पाणिं प्रगृह्य सबलोधगृहं निनेथ.
दूराद्दधात् समवरुह्य समन्तमेनम् उत्थाप्य भक्तकुलमौलिमथोपगूहन् हर्षान्विताक्षरगिरा कुशलानुयोगी पाणिं प्रगृह्य सबलोऽथ गृहं निनेथ नन्देतसाकममिताधरमर्चयित्वा तं यादवं तदुदितां निशमय्यवार्तम् गोपेषु भूपतिनिदेशकथां निवेद्य नानाकथाभिरिहतेन निशामनैषीः नन्देन साकममिताधरमर्चयित्वा तं यादवं तदुदितां निशमय्यवार्तां गोपेषु भूपतिनिदेशकथां निवेद्य नानाकथाभिरिहतेन निशामनैषीः चन्द्रागृहे किमुत चन्द्रभगागृहेनु राधागृहेनु भवने किमु मैत्रविन्दे धूर्तो विलम्बित इति प्रमदाभिरुच्चैः आशङ्कितो निशिमरुत्पुरनाथपायाः चन्द्रागृहे किमुत चन्द्रभगागृहेनु राधागृहेनु भवने किमु मैत्रविन्दे धूर्तो विलम्बित इति प्रमदाभिरुच्चैः आशङ्कितो निशिमरुत्पुरनाथपायाः नारायण अखिलगुरो भगवन्नमस्ते इति 270तमदशकं समाप्तं। सर्वं శ్రీకృష్ణార్పణమస్తు. శ్రీమన్నారాయణీయం 73వ దశకం. శ్రీమన్నారాయణీయం 370తమం దశకం. శ్రీకృష్ణస్య మధురాయాత్ర. నిశమయ్య తవాథయానవార్తాం భృశమర్తాః పశుపాలబాలికాస్తాః కిమిదం కథం నితీమాః సమవేతాః పరిదేవతాన్యకుర్వన్. నిశమయ్య తవాథయానవార్తాం భృశమర్తాః పశుపాలబాలికాస్తాః కిమిదం క్వతం నితీమాః సమవేతాః పరిదేవతాన్యకుర్వన్. కరుణానిధిరేష నందసూనుః కథమస్మాన్ విసృజేదన్యన్యనాథాః బత నః కిముదైవమేవమాసీత్ ఇతి తాస్త్వద్గతమానసా విలేపుః. కరుణానిధిరేష నందసూనుః కథమస్మాన్ విసృజేదనన్యనాథాః బత నః కిముదైవమేవమాసీత్ ఇతి తాస్త్వద్గతమానసా విలేపుః. కరుణానిధిరేష నందసూనుః కథమస్మాన్ విసృజేదనన్యనాథాః బత నః కిముదైవమేవమాసీదితి తాస్త్వద్గతమానసా విలేపుః. చరమప్రహరే ప్రతిష్ఠమానః సహ పిత్రా నిజమిత్రమండలైశ్చ పరితాపభరం నితంబినీనాం శమయిష్యన్ విముచః సఖాయమేకం. చరమప్రహరే ప్రతిష్ఠమానः సహ పిత్రా నిజమిత్రమండలైశ్చ పరితాపభరం నితంబినీనాం శమయిష్యన్ వ్యముచః సఖాయమేకన్. అచిరాదుపయామి సన్నిధిం वो భవతా సాధుమయైవ సంగమశ్రీః అమృతాంబునిధౌ నిమజ్జయిష్యే ధృతమత్యాశ్వసితావధూరకార్షీః. అచిరాదుపయామి సన్నిధిం वो భవతా సాధుమయైవ సంగమశ్రీః అమృతాంబునిధౌ నిమజ్జయిష్యే ధృతమిత్యాశ్వసితావధూరకార్షీః. సవిషాదభరం సయాంచముచ్చైః అతిదూరం వనితాభిరీక్ష్యమాణః మృదు తద్దిశపాతయన్నపాంగాన్ సబలో క్రూరరథేన నిర్గతో భూః. సవిషాదభరం సయాంచముచ్చైరతిదూరం వనితాభిరీక్ష్యమాణః
मृदु तद्दिशपातयन्नपाङ्गान् सबलो क्रूररथेन निर्गतो भूः अनसा बहुलेन वल्लभानां मनसा चानुगतोऽथ वल्लभानां वनमार्तमृगं विशन्न वृक्षं समतीतो यमुनातटीमयासीः अनसा बहुलेन वल्लभानां मनसा चानुगतोऽथ वल्लभानां वनमार्तमृगं विषण्णवृक्षं समतीतो यमुनातटीमयासीः माय निमज्य वारिणि त्वाम् अभिवीक्ष्याथ रथेऽपि गान्धिनेयः विवशो जनिकिन्विदं विभोस्ते ननु चित्रं त्ववलोकनं समन्तात् नियमाय निमज्य वारिणि त्वामभिवीक्ष्याथ रथेऽपि गान्धिनेयः विवशो जनिकिन्विदं विभोस्ते ननु चित्रं त्ववलोकनं समन्तात् पुनरेष निमज्य पुण्यशाली पुरुषं त्वां परमं भुजङ्गभोगे अरिकम्बुगदाम्बुजैः स्फुरन्तं सुरसिद्धौघपरीतमालुलोके पुनरेष निमज्य पुण्यशाली पुरुषं त्वां परमं भुजङ्गभोगे अरिकम्बुगदाम्बुजैः स्फुरन्तं सुरसिद्धौघपरीतमालुलोके सतता परमात्मसौख्यसिन्धौ विनिमग्नः प्रणुवन् प्रकारभेदैः अवलोक्य पुनश्च हर्षसिन्धोः अनुवृत्त्या पुलकावृतो ययौ त्वां सतता परमात्मसौख्यसिन्धौ विनिमग्नः प्रणुवन् प्रकारभेदैः अविलोक्य पुनश्च हर्षसिन्धोरनुवृत्त्या पुलकावृता ययौ त्वाम् किमु शीतलिमा महाञ्जले यत् पुलकोऽसाविति चोदितेन तेन अतिहर्षनिरुत्तरेण सार्धं रथवासी पवनेश पाहि मां त्वं किमु शीतलिमा महाञ्जले यत् पुलकोऽसाविति चोदितेन तेन अतिहर्षनिरुत्तरेण सार्धं रथवासी पवनेश पाहि मां त्वं शान्ताकारं भुजगशयनं पद्मनाभं सुरेशं विश्वाधारं गगनसदृशं मेघवर्णं शुभाङ्गं लक्ष्मीकान्तं कमलनयनं योगिहृद्यानगम्यं वन्दे विष्णुं भवभयहरं सर्वलोकैकनाथं नारायण अखिलगुरो भगवन्नमस्ते इति 370तमदशकं सम्पूर्णं सर्वं श्रीकृष्णार्पणमस्तु।